शुक्रदेवैस्तन्नो रास्वसवहो भूरिमन्व स्वाहा ॐ त्वदग्ने काव्यात्मन्मानीषा स्वदुःखाया आयन्ते राध्यानि त्वदेति त्रिवीणं वीरवेशा यथा दीयेदाशुषे मर्त्या आय स्वाहा ॐ त्वद्वाजीवाजम्भरो विहाय अभिष्टकृत्या आयते सत्यसुष्मः त्वद्रयर्देवजोतो वयो भस्वदाशुर्जोजवाङ् अग्ने अर्वा स्वाहा ॐ त्वामग्ने प्रथममन्दे भजन्तो देवं मर्ता अमृतमन्द्रजह्वम् वेषोजुतमावि वासन्ति धीभिर्दमो सङ्ग्रहवातिममोरं स्वाहा ॐ आरे अस्मदमातिमारे अम्हा आरे विश्वान्तुर्मदीयन्निवासि दोषा शिवः सहसः सोनो अग्नेयन्देव आशित्सजासे स्वस्ति स्वाहा ॐ यस्त्वामग्न इरधाते गतस्रग्रस्ते अन्नं कृणवंसस्मिन्नहन् ससद्युम्नेरभ्यस्तु प्रसक्षत्तवक्रत्वा जातवेदश्च कित्वान् स्वाहा ॐ यद्भयस्ते भरच्छश्रमाणो महो अग्ने अनीकमासा पर्यन् स एधानः प्रतीदोषामुषा सम्पुष्यन् रयन् सादरेघ्नन्नमित्रान् स्वाहा ॐ अग्निरेशे बृहतः क्षत्रियस्याग्निर्वाजस्य परमस्य राजः ततः आतिरत्नं विदते जविष्ठो व्यार्षङ्मर्त्याय स्वधावान् स्वाहा ॐ यच्छिद्यते पुरुषत्राजा विष्टाचित्तिभिश्च क्रमागच्छिदागाः क्रुधीश्वा अस्मान् अदितेरनागान्येनां सुजुष्टतो विश्वागग्ने स्वाहा ॐ महस्येदग्नेनासो अभीका ऊर्वात् देवानामुतमर्त्यानां माते सखा आजस्ततपितॄषां यच्छा आतोकायतनायाशयो स्वाहा ॐ यथा आहत्यद्वासवो गौर्यं चित्पतिषदाममञ्जलाय तत्राः एवोश्वा अस्मन्मञ्जलाव्यं हः प्रदार्यग्ने प्रतरणाय स्वाहा ॐ प्रत्यग्ने ऋषसामग्रामख्यद्विभातीनां सुमनारत्नधेयम् यातमश्विना सुकृतो द्रवणमुत्सोर्यो ज्योतिषा देव एति स्वाहा ॐ ऊर्ध्वं भानं साविदा देवो अश्रेत्रत्सन्दविद्वत्कविशो न सत्त्वा अनुव्रतं वरुणो यन्ति पित्रो यत्सूर्यं दिव्यारोहयन्ति स्वाहा ॐ यं सेवकृण्वन्तमासे विपृचे ध्रुवक्षे मा अनापश्यन्तो अर्थम् तं सूर्यं हरितः सप्तजह्वे स्वशं विश्वस्य गातो वहन्ति स्वाहा ॐ महिष्ठेभिर्विहरण्यास्तन्दोमव्युयन्नसीदं देवमस्मा दलिद्भदोष्पयः सूर्यस्य जन्मे वावाधुष्टमो स्वाहा ॐ अनायतो अनेबद्धः कथायन्यङ्गुत्तानो वापद्यतेन कया जातस्वधया कोदादर्शदिवस्कम्भस्य प्रोजत्पादिनाकं स्वाहा ॐ प्रत्यग्निर्षसो जातवेदाख्यद्देवो रोचमानामहोभिः आनासत्योरुजार्थेनेमं यज्ञमुपानो जातमच्छः स्वाहा ॐ ऊर्ध्वं केतुं साविता देवो अश्रे ज्योतिर्विश्वस्मै भुवानाय कृण्वन् आप्राज्या वा पृथिवी अन्तरिक्षं विसूर्यो रश्मिभिश्चैकीतानः ॐ आवहं यरुणेर्ज्योतिषागान् मित्राश्वभिश्चैकीताना प्रबोधयन्ति सुविदाया देव्यो उषायीते सुविचार्थेन स्वाहा मरुतो नो वर्त्मानो भवन्यते द्रन्दैवीर्विशो मरुतो नो वर्त्मानो भावन्य एवमिमं यजामानन्दैवीश्च विशो मानुषेश्चानो वर्त्मानो भूयासु स्वाहा यमगस्तनिशामानाः सिन्धोरिव प्राध्वनेषु घनासो वादप्रमेयः पतयन्ति यक्वा स्वाहा घृतस्य धारा रुषो न भाजिकाष्ठा भिन्दन्नोर्मिभिः पिन्वामानः अभिप्रावन्त समाने वयोषा कल्याण्यस्मयामानासो अग्निं स्वाहा घृतस्य धारा समिधो न सन्तता योषाणो हर्यति जातवेदाः
कन्या इव वहतु मे तवा ओ अन्यञ्जाना अभिचाकशीमि स्वाहा यत्र सोमः सूयते यत्र यज्ञाघृतस्य धारा अभितत्पावन्ते अभ्यर्धतसुष्टुलिङ्गव्यामाजिमस्मासु भद्राद्रवीणानि धत्ता घृतस्य धारा यन्नायत देवता नो घृतस्य धारा मधो मत्पवन्ते स्वाहा धामन्ते विश्वं भुवनमधिश्रितमन्तः समुद्रे हृद्यन्तरायुषि अपामनीकेतविधेय आभृतस्तमस्य ममधो मन्दन्त ऊर्मिं स्वाहा वाजश्च मे प्रथमश्च मे प्रयातिश्च मे प्रसीदिश्च मे धीतिश्च मे क्रतुश्च मे स्वरश्च मे श्लोकश्च मे श्रावश्च मे श्रुतिश्च मे ज्योतिश्च मे स्वश्च मे यज्ञेन कल्पन्ताग् स्वाहा प्राणश्च मे पानश्च मे व्यानश्च मे सूच मे चित्तं च महाधीरं च मे वाक् च मे मनश्च मे चक्षुश्च मे श्रोत्रं च मे दक्षश्च मे बलं च मे यज्ञेन कल्पन्ताग् स्वाहा ओजश्च मे सहश्च म आत्मा च मे तनोश्च मे शर्मा च मे वर्मा च मे इङ्गानि च मे स्थीनि च मे परोगानि च मे शरीराणि च आयुश्च मे जरा च मे यज्ञेन कल्पन्ताग् स्वाहा ज्येष्ठ्यं च महाधिपत्यं च मे मन्युश्च मे भामश्च मे अवश्च मे भश्च मे जयमा च मे महिमा च मे वरिमा च मे प्रतिमा च मे वर्षिमा च मे द्राघिमा च मे वृद्धं च मे वृद्धिश्च मे यज्ञेन कल्पन्ताग् स्वाहा सत्यं च मे श्रद्धा च मे जगच्च मे धनं च मे विश्वं च मे महश्च मे क्रीडा च मे मोदश्च मे जातं च मे जनिष्यमानं च मे सूक्तं च मे सुकृतं च मे यज्ञेन कल्पन्ताग् स्वाहा वित्तं च मे वेद्यं च मे भूतं च मे भविष्यच्च मे सुगं च मे सुपथ्यं च वरुद्धं च वरुद्धिश्च मे क्लप्तं च मे क्लप्तिश्च मे मतिश्च मे सुमतिश्च मे यज्ञेन कल्पन्ताग् स्वाहा यन्ता च मे धर्ता च मे क्षेमश्च मे धृतिश्च मे विश्वं च मे महच्च मे संविच्च मे ज्ञात्रं च मे क्षीरं च मे लयश्च मे सोश्च मे प्रसोश्च मे यज्ञेन कल्पन्ताग् स्वाहा सञ्च मे मयश्च मे प्रियं च मे नुकामश्च मे कामश्च मे सोमनसश्च मे भगश्च मे द्रवीणं च मे भद्रं च मे श्रेयश्च मे वसीयश्च मे यशश्च मे यज्ञेन कल्पन्ताग् स्वाहा ऊर्च मे सोनृता च मे पयश्च मे रसश्च मे घृतं च मे मधो च मे सग्धिश्च मे सपीतिश्च मे कृषिश्च मे वृष्टिश्च मे जैत्रं च औद्भिद्यं च मे यज्ञेन कल्पन्ताग् स्वाहा ऋतं च मे मृतं च मे यक्ष्मं च मे नामयश्च मे जीवातुश्च मे दीर्घायुत्वं च मे न मित्रं च मे भायं च मे सुगं
शयनं च मे शयानं च मे सोषाश्च मे सुविरं च मे यज्ञेन कल्पन्ताग्रस्वाहा रयश्च मे रायश्च मे पुष्टं च मे पुष्टिश्च मे विभुजा मे प्रभुजा मे पूर्णं च मे पूर्णतारं च मे कुयावं च मे क्षेदं च मे अन्नं च मे क्षुश्च मे यज्ञेन कल्पन्ताग्रस्वाहा व्रीहयश्च मे यवाश्च मे माशाश्च मे तिलाश्च मे मुद्गाश्च मे खल्वाश्च मे प्रियङ्गाश्च मे नावश्च मे श्यामकाश्च मे नीवाराश्च मे गोधूमाश्च मे मसूराश्च मे यज्ञेन कल्पन्ताग्रस्वाहा अस्माच मे मृत्तिका च मे गिरयश्च मे पर्वताश्च मे सिकादाश्च मे वनस्पतयश्च मे हिरण्यं च मे यश्च मे सीसं च मे त्वपो च मे श्यामं च मे लोहं च मे यज्ञेन कल्पन्ताग्रस्वाहा अग्निश्च आपश्च मे विरुधश्च औषधयश्च मे कृष्णवत्याश्च मे कृष्णवत्याश्च मे ग्राम्याश्च मे पशवारण्याश्च मे वित्तं च मे वित्तिश्च मे भूतं च मे भूतिश्च मे यज्ञेन कल्पन्ताग्रस्वाहा वसो च मे वसतिश्च मे कर्म च मे शक्तिश्च मे अर्धश्च मे यामश्च म इत्या च मे गतिश्च मे यज्ञेन कल्पन्ताग्रस्वाहा अग्निश्च म इन्द्रश्च मे सोमश्च म इन्द्रश्च मे सविता च म इन्द्रश्च मे सरस्वती च म इन्द्रश्च मे पूषा च म इन्द्रश्च मे बृहस्पतिश्च म इन्द्रश्च मे यज्ञेन कल्पन्ताग्रस्वाहा मित्रश्च म इन्द्रश्च मे वरुणश्च म इन्द्रश्च मे धाता च म इन्द्रश्च मे त्वष्टा च म इन्द्रश्च मे मरुतश्च म इन्द्रश्च मे विश्वे च मे देवा इन्द्रश्च मे यज्ञेन कल्पन्ताग्रस्वाहा पृथिवी च म इन्द्रश्च मे अन्तरिक्षं च म इन्द्रश्च मे द्यौश्च म इन्द्रश्च मे समाश्च म इन्द्रश्च मे नक्षत्राणि च म इन्द्रश्च मे दिशश्च म इन्द्रश्च मे यज्ञेन कल्पन्ताग्रस्वाहा अग्निश्च मे रश्मिश्च मे दाभ्यश्च मे धीपतिश्च मे उपाग्निश्च मे अन्तर्यामश्च म ऐन्द्रवायवश्च मे स्वाहा रुद्रमुतसुनोति वाजमिन्द्रायो अग्निसहुरी सपर्यात् इरज्यन्तावसव्यस्य भूरे सहस्तमा सहसा वाजयन्ता स्वाहा षणेभ्यः प्रदनाहवेश प्रपृथिव्यारिचाथे दिवश्च प्रसिन्धुभ्यः परिगिरिभ्यो महित्वा प्रेन्द्राग्ने विश्वा भुवनात्यन्या स्वाहा मरुतो यस्य हिक्षये पाथा दिवो विमहसः ससुगोपातमो जन स्वाहा यज्ञैर्वा यज्ञवाहसो विप्रस्य वाहतीनाम् मरुतः शृणुताः वग्गस्वाहा श्रियसेकं भानुभिः सम्मिमिक्षिरेते रश्मिभिस्तारक्मभिः सुखादयः ते वाशीमन्त इष्मिणो अभिरवो विद्रे సెరెనిటీ మోడల్ హై స్కూల్ విద్యార్థులకు అమ్మఒడి సామాన్యులకు అందుబాటులో ఉన్న బడి సెరెనిటీ మేడ్చల్ జిల్లాలో మేటిగా నిలిచి సాటిలేని ఫలితాలను సాధిస్తున్న నంబర్ 1 స్కూల్ సెరెనిటీ మా ప్రత్యేకతలు ప్రతి విద్యార్థి పట్ల వ్యక్తిగత శ్రద్ధ యాక్టివిటీ బేస్డ్ లెర్నింగ్ అండ్ డిజిటల్ క్లాస్ రూమ్స్ కంప్యూటర్ ల్యాబ్ 100% ఫలితాలు స్పోర్ట్స్ అండ్ కల్చరల్ యాక్టివిటీస్ యోగా అబాకస్ మరియు వేదిక్ మ్యాథ్స్ ఎడ్యుకేషన్ ప్లీజ్ విజిట్
Serenity Model High School, Nagaram. Admissions are in progress. Call 040-271-46899 and 040-271-48699. प्रियस्य मारुतस्य धाम्ना स्वाहा क्षयन्नस्मभ्यमसुरप्रजयधोराजन्नेनागोंसश्रधः कृतानि स्वाहा तमं वरुणपाशमस्मदवाधमं विमध्यमग्श्रुथाय अथा वयमादित्यव्रते तवानाकसो अदितये स्याम स्वाहा नक्षत्र आभुवदूते सदा वृधः सखा कयाशजिष्ठया भृता स्वाहा अद्ययुङ्क्ते ऋतुवातश्च इमीवतो भामिनो दुर्हृणायोन् आसन्निशोन् हृत्स्वसोमयो भोन् जजेषां भृत्यां ऋणधः सजीवात् स्वाहा अग्नेनय सुपधाराये अस्मान् विश्वानि देववयुनानि विद्वान् युजोध्यस्मज्जोहराणमेन भूयिष्ठान् देनमभुक्तिं विधेम स्वाहा देवानामपि पन्थामगन्मयच्छक्नवाम तदनुप्रवोढुम् अग्निर्विद्वान् सजजात् सेदुहोतासो अध्वरान् सरतोन् कल्पयाति स्वाहा शन्नो भवन्तु वाजिनो हवेषु देवता दाम तत्र वस्वर्गाः जम्भयन्तो हिमृगो रक्षागो सधने हेम्यस्मद्युजभन्नमीभा स्वाहा देवतवाजनो नोधनेषु विप्रा अमृतारतज्ञाः अस्य मध्वः पिबतमादयत्वं द्रप्तायातपथिभिर्देवयानैः स्वाहा अप्स्वग्नेदधिष्ठवसौषधीरनुरुध्यसे गर्भे सञ्जायसे पुनः स्वाहा सोमद्युमाकुम् असि वृषा देव वृषव्रतः वृषाधर्माणि दधशे स्वाहा इमं मे वरुणश्रुधे हवमद्याजमृडया त्वामवस्युराचके स्वाहा स्वायामि ब्रह्मणा वन्दमानस्तदाशास्ते यजमानो हविर्भिः अहेडमानो वरुणे हवोऽध्युरुषगुं समान आयुः प्रमोषी स्वाहा अग्ने वरुणस्य विद्वान् देवस्य हेडो वयासि शिष्ठाः यजिष्ठो वह्नितमश्रोदजानो विश्वात् वेदागोऽसि प्रममुक्त्यस्मत् स्वाहा वन्नो अग्नेवमो भवोति नेदिष्ठो अस्या उषसो व्यष्टौ अवयक्ष्मणो वरुणकोरराणो वीहिमृडीककुं सुहवो रजेधि स्वाहा साधयामि स्वाहा अपान्त्वा भस्मन् साधयामि स्वाहा ज्योतिष साधयामि स्वाहा अपान्त्वा जने साधयामि स्वाहा सदने सीद स्वाहा समुद्रे सदने सीद स्वाहा सदने सीद स्वाहा अपाङ्क्षये सीद स्वाहा सीद स्वाहा अपान्त्वा सदने साधयामि स्वाहा सदस्थे साधयामि स्वाहा अपान्त्वा पुरीशे साधयामि स्वाहा योनौ साधयामि स्वाहा अपान्त्वा बाधसे साधयामि स्वाहा त्रिष्टुप्छन्द स्वाहा अनुष्टुप्छन्द स्वाहा अयं प्राणो भौवायनो वसन्तः प्राणायनो गायत्री वासन्ती गायत्रीजी गायत्रं गायत्रादुपागुंशुरुपागुंशोस्त्रिवृत्रिवृत रथन्तरात्वतिष्ठ अर्जुप्रजापतिगृहीतया त्वया प्राणं गृह्णामि प्रजाभ्यः स्वाहा अयं दक्षिणा विश्वकर्माणस्य मनो वैश्वकर्मणं ग्रीष्मो मानसस्त्रिष्टुग्रैष्मे त्रिष्टुभाइडमैनादन्तरिजामोऽन्तरिजामात् पञ्चदशः बृहद्बृहतो भरद्वाज प्रजापतिगृहीतया त्वया गृह्णामि प्रजाभ्यः स्वाहा अयं पश्चात् विश्वविजयास्तस्य चक्षुर्वैश्वविजय संवर्षाणि चाक्षुषाणि जगदेवारुषे जगत्यार्क्षमवृक्षमात् शुक्रः शुक्रात् सप्तदशः सप्तदशात् वैरोपं वैरोपात् विश्वामित्रऋषिः प्रजापतिगृहीतया त्वया चक्षुर्गृह्णामि प्रजाभ्यः स्वाहा श्रोत्रकुं सौवकुं शरच्छ्रौत्र्यनुष्टुप्छारत्यनुष्टुभस्वारक्कुस्वारान् मन्थी मन्थिन विकुंश एकविकुंशात् वैराजं वैराजात् च पदग्निर्ऋषः प्रजापतिगृहीतया त्वया श्रोत्रं गृह्णामि प्रजाभ्यः स्वाहा इयमुपरि मतिस्तस्यैवाङ्गादिहेमन्तो वाच्याजनः पङ्क्तिर्हैमन्ती पङ्क्तीनि धनवन्निधनवद आग्रयण
ैवतेशाक्वरदैवताभ्यां विश्वकर्मऋ प्रजापति गृहीतया त्वया वाचं गृह्णामि प्रजाभ्यः स्वाहा वसन्तादूनामग्निर्देवता ब्रह्मद्रविणं स्तोमस्स उपञ्चदशवर्तनिस्त्रियविर्वदः कृतमयानां पुरो वातो वातस्तानकर्षिः पितरः पितामहाः परे वरे तेन पान्तु तेन तस्मिन् ब्रह्मण्यस्मिन् क्षत्रे ग्रीष्मादूनामिन्द्रो देवता क्षत्रं द्रविणं पञ्चदशस्तामस्स उपञ्चदशवर्तनित्यवाट्वजस्त्रेदाजानान् दक्षिणा आतो वातः सनातनार्षः वर्षार्दूनां विश्वे देवा देवता द्रविणको सप्तदश पञ्चदशस्तोमस्सौ सप्तदशवर्तनिर्दित्यवाट्वजस्त्रेदाजानान् दक्षिणाद्वातो वातः अर्षिः पितरः पितामहाः परे वरे तेन पान्तु तेनो वन्दस्मिन् ब्रह्मन्नस्मिन् क्षत्रे स्यामादिश्यस्यां पुरोधायामस्मिन् कर्मन्नस्यां देवहूत्यागु स्वाहा उदीचेदिशाकोशरदृतूनां मित्रावरुणो देवता पुष्टं द्रविणमेकविकोटस्तामस्सौ त्रिणववर्तनिस्तुर्यवाट्वज आस्कन्धो जानामुत्तराद्वादो वातः प्रत्तरिषः पितरः पितामहाः परे वरे तेन पान्तु तेन वन्दस्मिन् ब्रह्मन्नस्मिन् क्षत्रे स्यामादिश्यस्यां पुरोधायामस्मिन् कर्मन्नस्यां देवहूत्यागु स्वाहा शशिरावृतोरां बृहस्पतिर्देवता वर्चो त्रिविणं त्रिणवस्तोमस्सौ त्रयस्त्रिपुंशवर्तनिः पष्ठवात्वजो विभूरजानां विश्वक्वातो वातः सुपर्णऋषिः पितरः पितामहाः परे वरे पान्तु तेनो वन्तस्मिन् ब्रह्मण्यस्मिन् क्षत्रे स्यामाशिष्यस्यां पुरोधायामस्मिन् कर्मण्यस्यां देवहूत्यागु स्वाहा ध्रुवक्षितिर्ध्रुवयो निर्ध्रुवासि ध्रुवाञ्योनिमासीदसाध्या उक्षस्य केतुं प्रथमं पुरस्तादश्विनाध्वर्यो साधयतामि हत्वा स्वाहा दक्षे दक्षपिते हसीददेवत्रा पृथिवी बृहतीरराणा स्वासस्थातनुभासं विशस्वपिते वैथि सोनव आसुषेवास्विना आध्वर्यो साधयतामि हत्वा स्वाहा राजिने वसुमदेव योधारयन्नावर्धबहुलको सुवीरम् अपामदिन्दुर्मदिं बाधमाना राजस्पोषे यज्ञपतिमा भजन्ते सुवर्धेः यजमानाय पोषमश्विनाध्वर्यो साधयतामि हत्वा स्वाहा पुरेशमसि देवयानीतान् त्वा विश्वे अभिगृह्णन्तु देवाः स्तोमपृष्ठा कृतवती हसीद प्रजावतस्पेत्रभिनायजस्वाश्विनाध्वर्यो साधयतामि हत्वा स्वाहा दिवो मूर्धा च पृथिव्यानाभिर्विष्टम्भने दिशामधिपत्ने भुवनानाम् ऊर्मिर्दत्सो अपामसे विश्वकर्मा दर्शिरश्विनाध्वर्यो साधयतामि हत्वा स्वाहा ऋतुभिः सजोर्विधाभिः सजोर्वसुभिः सजोर्देव सजोर्वयोनाथे देवैर्वयोनाथैरग्नये त्वा वैश्वानरायाश्विनाध्वर्यो साधयतामि हत्वा स्वाहा सजोरुतभिः सजोर्विधाभिः सजोर्देः सजो देवैर्वयोनाथैरग्नये त्वा वैश्वानरायाश्विनाध्वर्यो साधयतामि हत्वा स्वाहा ऋतुभिः सजोर्विधाभिः सजोरादित्यैः सजोर्देवैर्वयोनाथैरग्नये त्वा वैश्वानरायाश्विनाध्वर्यो साधयतामि हत्वा स्वाहा सजोरुतभिः सजोर्विधाभिः सजोर्विश्वैर्देवैः सजोर्देवैर्वयोनाथैरग्नये त्वा वैश्वानरायाश्विनाध्वर्यो साधयतामि हत्वा स्वाहा सजोर्विदभिः सजोर्विधाभिः सजोर्देवैः सजोर्देवैर्वयोनाथैरग्नये त्वा वैश्वानरायाश्विनाध्वर्यो साधयतामि हत्वा स्वाहा प्राणं मे पाहि स्वाहा मे पाहि स्वाहा व्यानं मे पाहि स्वाहा उर्व्या विभाहि स्वाहा श्रोत्रं मे श्लोकय स्वाहा स्वाहा ओषधीर्जन्म स्वाहा
पाहि स्वाहा चतुष्पादव स्वाहा पुष्टिमेरय स्वाहा त्रयविर्वयस्तिष्ठुप्छन्दः स्वाहा द्वयो विराट् छन्दः स्वाहा पञ्चाविर्वयो गायत्री छन्दः स्वाहा वय उष्णिहा छन्दः स्वाहा त्रियवाट्वयो नुष्टुप्छन्दः स्वाहा द्वयो बृहती छन्दः स्वाहा उक्षावयः सतो बृहती छन्दः स्वाहा वयः क्रकुच्छन्दः स्वाहा धेनुर्वयो जगति छन्दः स्वाहा वयः पङ्क्तिश्छन्दः स्वाहा वस्तावयो विबलं छन्दः स्वाहा वयो विशालं छन्दः स्वाहा पुरुषावयस्तन्द्रं छन्दः स्वाहा वयो नाधुष्टं छन्दः स्वाहा सिंहोहावयश्छदिश्छन्दः स्वाहा वयोधिपतिश्छन्दः स्वाहा क्षत्रं वयामयन्दं छन्दः स्वाहा वयः परमेष्ठी छन्दः स्वाहा मूर्धावयः प्रजापतिश्छन्दः स्वाहा अग्नि अव्यथमानामिष्टकान्द्रुकुंहतं युवं पृष्ठेन द्यावा पृथिवी अन्तरिक्षं च विबाधता स्वाहा विश्वकर्मात्मा साधयत्वन्तरिक्षस्य पृष्ठे यजस्वतीं बृहस्पतीं भास्वतीं सूर्यमतीमायात्यां भास्या पृथिवीमोर्वन्तरिक्षमन्तरिक्षं यच्छान्तरिक्षं दृगोहान्तरिक्षं माहिकंसेर्विश्वस्मै प्राणाय पानाय व्यानाय दानाय प्रतिष्ठायै चरित्राय स्वाभिपातमस्या स्वस्या छद्दिशा सन्तमेन दया देवतयाङ्गिरस्वध्रुवासीद स्वाहा राज्ञसि प्राचीदिक् स्वाहा विराडसि दक्षिणादिक् स्वाहा प्रतीचीदिक् स्वाहा स्वराडस्युदीचीदिक् स्वाहा बृहतीदिक् स्वाहा आयुर्मे पाहि स्वाहा मे पाहि स्वाहा अपानं मे पाहि स्वाहा मे पाहि स्वाहा चक्षुर्मे पाहि स्वाहा मे पाहि स्वाहा मनो मे जन्म स्वाहा मे पिन्व स्वाहा आत्मानं मे पाहि स्वाहा मे यच्छ स्वाहा मा छन्द स्वाहा छन्द स्वाहा प्रतिमा छन्द स्वाहा विच्छन्द स्वाहा पङ्क्तिश्छन्द स्वाहा छन्द स्वाहा बृहते छन्द स्वाहा छन्द स्वाहा विराट् छन्द स्वाहा छन्द स्वाहा त्रिष्टुप् छन्द स्वाहा छन्द स्वाहा पृथिवी छन्द स्वाहा छन्द स्वाहा द्यौश्छन्द स्वाहा नक्षत्राणि छन्द स्वाहा वाक् छन्द स्वाहा हिरण्यं छन्द स्वाहा अजा छन्द स्वाहा अग्निर्देवता स्वाहा सूर्यो देवता स्वाहा वसवो देवता स्वाहा आदित्या देवता स्वाहा मरुतो देवता स्वाहा इंद्र देवता स्वाहा मूर्धासिराट् स्वाहा यन्त्रियसि यमित्री स्वाहा ऊर्जे त्वा स्वाहा क्षेमाय त्वा स्वाहा ध्रुवासि धरणी स्वाहा आयुषे त्वा स्वाहा ओजसे त्वा स्वाहा आशुस्त्रिवुत् स्वाहा पंचदश स्वाहा सप्तदश स्वाहा तपो नवदश स्वाहा धरुण एकविंश स्वाहा संभरणस्त्रयो विंश स्वाहा गर्भाः पंचविंश स्वाहा कर्तुरेकत्रिंश स्वाहा ब्रह्मस्य विष्टपञ्चदस्त्रिंश स्वाहा इंद्रा आभारा सदाक्रातो वीतर्षानायि आविराम्बा तनां सामोह बाहोयरा स्वाहा ऐशिरानित्रेणे अथाह्या द्रागिर्वाणाः उपत्वाका मायी सा सृक्मायी उदे
పనేసియా మెరిడియన్ హాస్పిటల్స్ ప్రతి సామాన్యుడికి అందుబాటులో అంతర్జాతీయ వైద్య ప్రమాణాలతో వైద్యం, 24 గంటల అంబులెన్స్ సర్వీసుతో పాటు అత్యవసర సేవలతో ఏర్పాటైన చికిత్సా విభాగం. మా దగ్గర గుండె సంబంధిత, మూత్రపిండ, కాలేయ, కంటి జబ్బులకు, మోకాళ్ల శస్త్రచికిత్సతో పాటు కోవిడ్-19, బ్లాక్ ఫంగస్ వంటి వైరస్లకు, అన్ని రకాల ఆరోగ్య సమస్యలకు నమ్మకమైన అత్యాధునిక వైద్య చికిత్సను అందిస్తున్న హాస్పిటల్ పనేసియా మెరిడియన్ హాస్పిటల్స్. మీ ఆరోగ్య సమస్య ఏదైనా ఇప్పుడు పరిష్కారం సాధ్యం. సంపూర్ణ ఆరోగ్యం కోసం సంప్రదించండి పనేసియా మెరిడియన్ హాస్పిటల్స్, ఆపోజిట్ భీరంగూడ కమాన్, ఆర్సీపురం, సంగారెడ్డి డిస్ట్రిక్ట్, పిన్ కోడ్ 502032. సంప్రదించాల్సిన ఫోన్ నెంబర్ 0845524177 మరియు 7893757770. स्वाहा अदाहरिंद्र गिर्वाना उपत्वाकामायी महा महायी उदेवानां दावो दाभोहायि स्वाहा अदाहरिंद्र उपत्वाकामा इमाः इसासृक्मायि उदौ इवाः मां तावोवा उदाभिरे स्वाहा प्रजापतेः सीदन्ति ये द्वे सा ईदन्तस्तेवयो गोश्रायस्ते माधोर्मा विरोवा इवाक्षणाः आभिद्वामा इन्द्रनो नो मा स्वाहा सीदन्तस्तेवयो गो श्रीस्तेर्मधोमा दिवाः इत्वामा इन्द्रनो नो मा उहुवाः बो वा स्वाहा पथस्थोमने द्वे वायामुत्वामा पूर्व्या स्थोर्नकश्चिद्धरान्त आस्यवाः वज्रं हावा मा होहायि स्वाहा वयमुत्वामपूर्व्यस्थुरन्न कश्चिद्धरं तवो वा हावास्यावः हाववज्रं चित्रा हायि हवा मा उहुवाः बो वा स्वाहा वसिष्ठस्य सौभरे द्वे विश्वतो हाबो दाश्वनया हाउवो हा अभरा भारा यन्त्वा सविष्ठमायि महा
स्वाहा विश्वतो दावन् विश्वतो नया यन्त्वा सवेष्ठामायि महाओहोबाहोला स्वाहा वासुमन्दे द्वे एषा ब्रह्मा उवा ये त्रिया इंद्रो नाम श्रोता उवा ये गृणाया स्वाहा एषा एषा ब्रह्मा ब्रह्माया त्रिया उवा उवा आइन्द्रो आइन्द्रो नाम श्रोता उवा उवा गृणाओ स्वाहा कावर्षाणि एषा ओवा ब्रह्माया ऋत्विया आइन्द्रो इनामा श्रोतो गृणाओ बावो इडा स्वाहा वो ये ब्रह्माया ऋत्विया इंद्रो नमाश्र तो गृणायि वो ये सुवर्वते स्वाहा ये शब्दब्रह्मया ऋत्विया इंद्रो नाम वोश्र तो गार्ना उवा स्वाहा प्रजापतेः श्योकानुश्योकानि त्रीणि हावस्वरदा ब्रह्मणा ओवा इन्द्रमाहयान्तोर्कैः अवार्धया नये हन्तवा श्योकः स्वाहा हावभिस्वरता ब्रह्मणा इन्द्रमाहयान्तोर्कैः अवार्धया नये हन्तवा शोकायता स्वाहा हावस्वरता स्वराता अनावस्ते रथमश्वायाताक्षो हावस्वरता स्वरात स्वराता त्वष्टावज्रं पुरोहोताद्युमन्ता हावस्वरता स्वरात स्वराता ओहोवा स्वराता स्वाहा वाचसामने द्वे औहो ईशं पादं माघम्राया वो इशिनाये नाकाममव्रतो हिनोति न स्पृशाद्र इमो इडा सदा
वायुरो वो बा पासः स्वाहा मरुतांच सामा आयाहि बनासासः गावस्सचन्तावानि यादो दावीरो स्वाहा वैश्वामित्र ओ वा उपप्रक्षे मधुमते क्षयन्तवो वो वायुपुष्ये मरुद्धीमहे विराक्षिराः येषवापारतो यज्ञागदशः पञ्चोदन स्वाहा अपारतमेव यज्ञमाप्नोत्यपारमितं लोकमवारुन्धे यो ओजं पञ्चोदनं दक्षिणाद्योतिषं ददाति स्वाहा नास्यास्थेन विन्ध्यान्नमज्ञो निर्धायेत् सर्वामेनं समादायेदमेदं प्रवेशयेत् स्वाहा इदमेदमेवास्य रूपं धारयतेनेनं संगामयते येषं महवूर्जामस्मे दुहेयो ओजं पञ्चोदनं दक्षिणाद्योतिषं ददाति स्वाहा पञ्चारुक्मा पञ्चनवानि वस्त्रा पञ्चास्मै धेनवः कामदुघा भवन्ति यो ओजं पञ्चोदनं दक्षिणाद्योतिषं ददाति स्वाहा पञ्चारुक्मा ज्योतिरस्मै भवन्ति वर्मवासांसि तन्वे भवन्ति सर्गं लोकमश्नुते ओजं पञ्चोदनं दक्षिणाद्योतिषं ददाति स्वाहा या पूर्वं पतिं विद्वा धान्यं पारं पञ्चोदनं च तावजन्तो न वियोषत स्वाहा समानलोको भवतु नर्भुवापदे यो ओजं पञ्चोदनं दक्षिणाद्योतिषं ददाति स्वाहा अनुपूर्ववत्सान् धेनुमानट्वाहामुपबर्हाणं वासो हिरण्यं दत्त्वा देयन्ति दिवामुत्तमां स्वाहा आत्मानं पितरं पुत्रं पौत्रं पितामहं సంస్కృతి సంప్రదాయం ప్రేమ ఆప్యాయత రాజసం ఉట్టిపడే వేడుకలకు అనువైన ప్రదేశం ఎంఎల్ఎన్ కన్వెన్షన్ హాల్. కని విని ఎరుగని రీతిలో జరిగే మీ ఇంటి కళ్యాణ వైభోగానికి అందమైన కళ్యాణ వేదిక ఎంఎల్ఎన్ కన్వెన్షన్ హాల్. ఎంఎల్ఎన్ కన్వెన్షన్ హాల్ ప్రత్యేకతలు: సువిశాలమైన వెడ్డింగ్ హాల్, సెంట్రలైజ్ ఏసీ, బ్యాంకెట్ హాల్ మరియు విశాలమైన డైనింగ్ హాల్, వధువరుల కోసం ప్రత్యేక ఏసీ మరియు నాన్ ఏసీ గదులు, నక్షత్రాల వెలుగులో పచ్చని పచ్చికపై పార్టీల కోసం అనువైన గార్డెన్. ఎంఎల్ఎన్ కన్వెన్షన్ లో సీసీటీవీ పర్యవేక్షణతో పూర్తి భద్రత. ఎక్స్పీరియన్స్ అండ్ ప్రొఫెషనల్ వర్కర్స్ గల అన్నపూర్ణ గ్రూప్ వారి సేవలు. 2000 వాహనాలు పార్కు చేసేందుకు సువిశాల పార్కింగ్ సౌకర్యం. మీ ఇంట జరిగే అన్ని శుభకార్యాలకు, పెళ్లి, రిసెప్షన్, ఎంగేజ్మెంట్, బర్త్డేస్, గెట్ టుగెదర్, కార్పొరేట్ ఈవెంట్స్, ఏ ఇతర శుభకార్యాలకైనా అందమైన వేదిక ఎంఎల్ఎన్ కన్వెన్షన్ హాల్. బుకింగ్ కోసం సంప్రదించండి 7550438888 మరియు 7550428888. మా అడ్రస్ చీర్యాల లక్ష్మీ నరసింహస్వామి దేవాలయం ప్రక్కన, నియర్ ఔటర్ రింగ్ రోడ్, కీసరా జంక్షన్, చీర్యాల గ్రామం, మేడ్చల్ జిల్లా. మాతరంగే ప్రియాస్తానుపక్వయే స్వాహా యో వైనైదాఘన్నామర్తుం వేద ఏష వైనైదాఘోనామర్తుర్యతజః పంచోదనః నిరేవా ప్రేయస్య భ్రావ్యస్య శ్రియం దహతి భవత్యాత్మనా यो ओजं पञ्चोदनं दक्षिणाज्योतिषं ददाति स्वाहा यो वै कुर्वन्तन्नामर्तुं वेद कुर्वतीं कुर्वतीमेवा प्रेयस्य भ्रातृव्यस्य श्रियमादत्ते एष वै कुर्वन्नामर्तुर्यतजः पञ्चोदनः निरेवा प्रेयस्य भ्रातृव्यस्य श्रियं दहति भवत्यात्मना यो ओजं पञ्चोदनं दक्षिणाज्योतिषं ददाति स्वाहा यो वै संयन्तन्नामर्तुं वेद संयतेन संयतेमेवा प्रेयस्य भ्रातृव्यस्य श्रियमादत्ते एष वै संयन्नामर्तुर्यतजः पञ्चोदनः
निरेवा प्रेयस्य भ्रातरो यस्य श्रियं दहति भवत्यात्मना यो जम्बञ्चोदनं दक्षिणाज्योतिषं ददाति स्वाहा यो वै पिन्वन्तन्नामर्तुं वेद पिन्वतीं पिन्वतीमेवा प्रेयस्य भ्रातरो यस्य श्रियमादत्ते एष वै पिन्वन्नामर्तुर्यदजः पञ्चोदनः निरेवा प्रेयस्य भ्रातरो यस्य श्रियं दहति भवत्यात्मना यो जम्बञ्चोदनं दक्षिणाज्योतिषं ददाति स्वाहा यो वा उद्यन्तन्नामर्तुं वेद उद्यतेमेवा प्रेयस्य भ्रातरो यस्य श्रियमादत्ते एष वा उद्यन्नामर्तुर्यदजः पञ्चोदनः निरेवा प्रेयस्य भ्रातरो यस्य श्रियं दहति भवत्यात्मना यो जम्बञ्चोदनं दक्षिणाज्योतिषं ददाति स्वाहा यो वा अभिभवन्नामर्तुं वेद अभिभवन्देमेवा प्रेयस्य भ्रातरो यस्य श्रियमादत्ते एष वा अभिभोर्नामर्तुर्यदजः पञ्चोदनः निरेवा प्रेयस्य भ्रातरो यस्य श्रियं दहति भवत्यात्मना यो जम्बञ्चोदनं दक्षिणाज्योतिषं ददाति स्वाहा अदञ्चपचात पञ्चाचोदनान् सर्वादिशः सम्मानसः सद्रेचे सान्तर्देशाः प्रतिगृह्णन्तु तदेतं स्वाहा तास्ते रक्षन्तु तवद्भ्यामेदन्ताभ्याज्यं हविरतञ्जोऽहमि स्वाहा यो विद्यात् ब्रह्म प्रत्यक्षं परों क्षयस्या संभारार्चोगस्य नूक्यं स्वाहा सामानयस्य लोमानिहृदायमुच्यते परिस्तराणमिद्धवि स्वाहा पतिरथेतेन प्रतिपश्चादे भगजानं प्रेक्षादे स्वाहा यदाभिवदाति दीक्षामुपैति यदोदकं याचत्यपः प्रणाजति स्वाहा या एव यज्ञापः प्रणीयन्ते ता एव ता स्वाहा यत्तर्पणमाहरं द्विज एवाग्ने सोमेयः पशुर्बध्यते स एव स स्वाहा यदावसथान् कल्पयन्ति सदोहवधाना एव तत्कल्पयन्ति स्वाहा यदोपस्तृणन्ति बर्हिरेव तत्स्वाहा यदोपरिषयनमाहरन्ति स्वर्गमेव तेनालोकमवारुन्धे स्वाहा यत्काशिपोपबर्हणमाहरन्ति परिधया एव ते स्वाहा यदावसथाभ्यञ्जनमाहरन्त्याज्यामेव तत्स्वाहा यत्पुरापारिवेशात् खादमाहरन्ति पुरोडाशावेव तौ स्वाहा यदाशनकृतं क्वयन्तः विष्कृतामेव तद्भायन्ति स्वाहा ये व्रीहयोजवानि लोप्यन्ते शवा एव ते स्वाहा यान्यो लोखलमुसलानि ग्रावाण एव ते स्वाहा शूर्पं पवित्रं दुषारुजीषाभिषवाणीरापः स्वाहा स्वर्गर्विर्नेक्षाणमाजवानन्द्रोणकलशात् कुम्भ्यो वायव्यानि पात्राणीयमेव कृष्णाजिनं स्वाहा यजमान ब्राह्मणं वा एतदेधपतिः कुरुते हार्याणि प्रेक्षात इदं भूया इदामिति स्वाहा यदा भूयभूधरेदि प्राणमेव तेन वर्षेयां संकुरुते स्वाहा उपाहरति हवींश्यासादयति स्वाहा तेषामासन्नानामतिथिरात्मञ्जोहोति स्वाहा सृष्टाहस्तेन प्राणे यूपे सृकारेणावषट्कारेण स्वाहा एते वै प्रियाश्चाप्रियाश्चत्विजस्वर्गं लोकं गामयन्ति यदधीतय स्वाहा स एवं विद्वान् नद्विषतोन्नामश्नीयान्न मे एमां सितस्य न मे एमां समानस्य स्वाहा सर्वो वा एष जग्धपाप्मायस्यान्नामश्नन्ति स्वाहा सर्वो वा एष जग्धपाप्मायस्यान्नन्नाश्नन्ति स्वाहा
सर्वदा वाजेशयुतग्राभाद्रपावित्रो विताताध्वर आहृत यज्ञक्रतुर्य उपहरति स्वाहा प्राजापत्यो वा एतस्य यज्ञो वितातो य उपहरति स्वाहा प्रजापतेर्वादेश विक्रमानानुविक्रामते य उपहरति स्वाहा यो तीर्थीनां साहवनेष्मानसकारः पत्यो यस्मिन् भजन्ति सदक्षिणाग्निः स्वाहा इष्टं च वा एष पूर्तं च ग्रहाणामश्नाति यः पूर्वो तीर्थेरश्नाति स्वाहा पयश्च वा एष रसं च ग्रहाणामश्नाति यः पूर्वो तीर्थेरश्नाति ऊर्जां च वा एष स्फातिं च ग्रहाणामश्नाति यः पूर्वो तीर्थेरश्नाति स्वाहा प्रजां च वा एष पशूंश्च ग्रहाणामश्नाति यः पूर्वो तीर्थेरश्नाति स्वाहा कीर्तिं च वा एष दिशश्च ग्रहाणामश्नाति यः पूर्वो तीर्थेरश्नाति स्वाहा श्रियं च वा एष संविदं च ग्रहाणामश्नाति यः पूर्वो तीर्थेरश्नाति स्वाहा एष वा अतिधर्यश्रोत्रे यस्तस्मात् पूर्वो नाश्नीयात् स्वाहा अशिषावत्यतीतावश्नीयाद्यज्ञस्यासात्मत्वायाज्ञस्याविच्छेदाय व्रतं स्वाहा एतद्वा उस्वादीयो यदाधिगवं क्षीरं वा मांसं वा तदेव नाश्नीयात् स्वाहा स एवं विद्वान् क्षीरमोपसिच्योपहराति स्वाहा यावादग्निष्टोमेनेष्ट्वा ससामृद्धेनावरुन्धे तावादेनावरुन्धे स्वाहा स एवं विद्वान् सर्पिरोपसिच्योपहराति स्वाहा यावादतिरात्रेणेष्ट्वा ससामृद्धेनावरुन्धे तावादेनेनावरुन्धे स्वाहा स एवं विद्वान् मधोपसिच्योपहराति स्वाहा यावत्सत्र सत्येनेष्ट्वा ससामृद्धेनावरुन्धे तावादेनेनावरुन्धे स्वाहा स एवं विद्वान् मांसमोपसिच्योपहराति स्वाहा यावद्वादशाहेनेष्ट्वा ससामृद्धेनावरुन्धे तावादेनेनावरुन्धे स्वाहा स एवं विद्वानोदकमोपसिच्योपहराति स्वाहा प्रजानां प्रजराय गच्छति प्रतिष्ठां प्रजः प्रजानां भवति य एवं विद्वानोदकमोपसिच्योपहराति स्वाहा तस्मादुषा हिङ्ग्रोणोति सविता प्रस्तौति स्वाहा बृहस्पतिरोर्जयोद्गायति त्वष्टा पुष्ट्या प्रतिहरति विश्वे देवा निधनं स्वाहा निधनं भूत्याः प्रजायाः पशूनां भावति य एवं वेद स्वाहा तस्मावुद्यन् सूर्यो हिङ्ग्रोणोति सङ्गमः प्रस्तौति स्वाहा मध्यन्तेन उद्गायत्यपराह्नः प्रतिहरत्यस्तयन्निधनं स्वाहा निधनं भूत्याः प्रजायाः पशूनां भावति य एवं वेद स्वाहा तस्माभ्रोभवन् हिङ्ग्रोणोति स्तनयन् प्रस्तौति स्वाहा विद्योतामानः प्रतिहरति वर्षन्नुद्गायत्यतुर्णन् निधनं स्वाहा निधनं भूत्याः प्रजायाः पशूनां भावति य एवं वेद स्वाहा अतिथीन् प्रति पश्यति हिङ्ग्रोणोत्यभिवादति प्रस्तौत्युदगञ्जाचत्युद्गायति स्वाहा उपाहरति प्रतिहरत्युच्छिष्टन् निधनं स्वाहा निधनं भूत्याः प्रजायाः पशूनां भावति य एवं वेद स्वाहा సన్ లైఫ్ మల్టీ స్పెషాలిటీ హాస్పిటల్ ప్రజలకు నిరంతర వైద్య సేవలు అందిస్తున్న హాస్పిటల్. డయాబెటాలజీ, స్టెమ్ సెల్ ఫిజిషియన్ లో ఇండియాలోనే మొదటి డాక్టర్ గా పేరుగాంచిన డాక్టర్ విజయ్ భాస్కర్ గారు అత్యాధునిక విజ్ఞాన పరిజ్ఞానంతో అంతర్జాతీయ ప్రమాణాలతో సామాన్యులకు సైతం అందుబాటులోకి తెచ్చారు సన్ లైఫ్ మల్టీ స్పెషాలిటీ హాస్పిటల్ ను. అనుభవజ్ఞులైన వైద్యులతో అన్ని రకాల వైద్య సేవలు, ఆపరేషన్స్, సర్జికల్ ఎమర్జెన్సీలు, ప్లాస్టిక్ సర్జరీలు, చికిత్స అందించనున్నారు. 24 గంటలు అందుబాటులో ఫార్మసీ మరియు అంబులెన్స్ సౌకర్యం కలదు. సంప్రదించండి సన్ లైఫ్ మల్టీ స్పెషాలిటీ హాస్పిటల్, ధమ్మాయిగూడ. కాంటాక్ట్ నంబర్ 8121678234, 9700971100.